श्री श्री श्रुंगेरी श्री श्रीगणाधिपपञ्चरत्नं श्रीशृङ्गेरीजगद्गुरुश्रीसच्चिदानन्दशिवाभिनवनृसिंहभारतीमहास्वामिविरचितम् सरागलोकदुर्लभं विरागिलोकपूजितं सुरासुरैर्नमस्कृतं जरापमृत्युनाशकम् गुरुं श्रिया हरिं जयन्ति यत्पदार्चकन्नमामितं गणाधिपं कृपापयपयोनिधिम् गिरीन्द्रजामुकाम्बुजप्रमोददानभास्करं करीन्द्रवक्त्रमानतागसङ्गवारणोद्यतं सरिसृपेशबद्धकुक्षिमाश्रयामि सन्ततं शरीरकान्तिनिर्जिताब्जबन्धुबालसन्ततिम् शुकादिमौनिवन्दितं गकारवाच्यमक्षरं प्रकाममिष्टदायिनं सकामनं चकास चतुर्भुजैर्विकासि पद्मपूजितं प्रकाशितात्मतत्त्वकं नमाम्यहं गणाधिपम् नराधिपत्वदायिकम् स्वरादिलोकनायकं ज्वरादिरोगवारकं निराकृतासुरव्रजम् कराम्बुजोल्लसातृणीं विकारशून्यमानसैरुदा सदा विभावितं मुदा नमामि विघ्नपम् श्रमापनोदनक्षमं समाहितान्तरात्मनां सुमाधिभिं सदार्चितं क्षमानिधिं गणाधिपं रमादवादिपूजितं यमान्तकात्मसम्भवं शमादिषड्गुणप्रदं नमाम्यहं विभूतये गणाधिपस्य पञ्चकं ऋणामभीष्टदायकं प्रणामपूर्वकं जन पठन्ति ये मुदायुताः भवन्ति ते पुरं प्रगीत वैभवाजवात् चिरायुषोदिकश्रियसुसूनवो न संशयः इति श्रीगणाधिपपञ्चरत्नं सम्पूर्णम्